प्रबोधिमेधारिणः श्रीवासवीवासदेवता शुद्धोदकस्नानं समर्पयामि। हरिः ओं। हिरण्यणीं सुभद्रजहस्रजां चन्द्रां हिरण्मयीं लक्ष्मीं ध्यातवेदोऽहं विन्देयं गावस्वं कुर्यादहम् अश्वपूर्वां हरतपत्याम् अस्तिरातप्रबोधिनीं श्रियं देवीमुपक्वयं श्रीर्मादेवी सुततां पद्मवर्णां कालीभोपक्वये श्रियं चन्द्रां प्रभासां यशसा जलन्तीं श्रियं लोकिं देवदुःसाबुदारां तां तद्धरिं वृणो आदित्यवर्णो तपसो अधिजातं वनस्पति तव वृक्षो अदपिवान् तस्य बलानि तपसानुदन्तुं मयान्तरायस्य वाक्या लक्ष्मी उभैरुवां देवसुरां कीर्तिश्च बलिरासः पातोद्धोतोऽस्मिन् अरास्तेऽस्मिन् अभूतिभ संवृद्धञ्चां सर्वां निर्नतभे गृहतुं गन्धस्वां सर्वभूतानां ताभिवोपक्वये श्रियम् अश्वदायीजं गोदायि धनदायि महादनिं धनवेदुसतां देवीं सर्वकाम्बुगर्व बीजान्येव ब्रह्मद्विजोदेवीं पद्मप्रिये लक्ष्मीः पद्महस्ते पद्मालये पद्मदलाय लक्ष्मीं विश्वप्रिये विष्णु मनोनुकूलिं तत्त्वापद्मन्ति संविहत्वा यासावद्भासदस्तां विपुलकरिवत्सवक्त्राय साक्षिं गम्भीरा उत्तरादीं सनवरदिता स्वभ्रवस्तोत्तरीयं लक्ष्मीर्देवैर्गजेन्द्रैः मयि समरचितैः स्थापिता ऐपकुम्भैर्नित्यं सा सर्वमाङ्गल्ययुक्ता लक्ष्मीं केरसमुद्रराय तनयां श्रीरङ्गकामेश्वरीं दासीभूत समस्तदेव वरिदां लोकैकदीपाङ्कुरां श्रीमन्मन्द कटाक्षलब्ध विभव ब्रह्मेन्द्र गङ्गाधुरां त्वां त्रैलोक्य कुटुम्बी